ओम श्री गुरुभ्यो नमः। हरि ओम। ब्रह्म वा इदमग्र आसीत् स्वयं भेकमेव तदैक्षतमहद्वै यक्षं तदेकमेव स्मिहन्ताहमदेव मन्मात्रं द्वितीयं देवं निर्मम इति तदभ्यस्त्राम्यदभ्यतपत्समतपता तस्य शान्तस्य तप्तस्य सन्तप्तस्य ललाटे स्नेहो यदार्द्रमाजायत तेनानन्दत्तमब्रवीत् महद्वै यक्षं सुवेदमविदमहमिति तद्यद्ब्रवीत् महद्वै यक्षं सुवेदमविदमहमिति तस्मात् सुवेदो भवता तं वा एतं सुवेदं सन्तं स्वेद इत्याचक्षते परोक्षेण परोक्षप्रिया इव हि देवा भवन्ति प्रत्यक्षद्विषः।